अथ दशमः सर्गः। कैकेय्यनुनयः। विदर्शिता यदा देवी कुब्जया पापया भृशं तदा शेते स्म सा भूमौ दिग्धविद्देव किन्नरी निश्चित्या मनसा कृत्यं सा सम्यगतिभामिनी मन्थरायै शनैः सर्वम् आचचक्षे विचक्षणा सा दीना निश्चयं कृत्वा मन्थरा वाक्यमोहिता नागकन्ये विनिश्वस्या दीर्घमुष्णं च भामिनी मुहूर्तं चिन्तयामासा मार्गमात्मा सुखावहं सा सुहृच्छार्थकामा च तन्निशम्यानि सुनिश्चयं बभूवा परमप्रीता सिद्धिं प्राप्येव मन्थरा अथा सामर्षिता देवी सम्यक् कृत्वा विनिश्चयं संविवेशाबला भूमौ निवेश्या प्रकुटिं मुखे ततश्चित्राणि माल्यानि दिव्यान्याभरणानि च अपविद्धानि कैकेय्या तानि भूमिं प्रपेदिरे तया तान्यापविद्धानि माल्यान्याभरणानि च अशोभयन्त वसुधां नक्षत्राणि यथा नभः क्रोधागारे निपतिता सा बभौ मलिनाम्बरा एकवेणीं दृढं बद्ध्वा गतस्तत्त्वेव किन्नरी अज्ञाप्यातु महाराजो राघवस्याभिषेचनम् उपस्थानमनुज्ञाप्या प्रविवेशानिवेशनम् अद्य रामाभिषेको वै प्रसिद्धा इति जग्निवान् प्रियार्हं प्रियमाख्यातुं विवेशान्तःपुरं वशि स कैकेय्या गृहं श्रेष्ठं प्रविवेशा महायशाः पाण्डराभ्रामिवाकाशं राहुयुक्तं निशाकरः शुकाबर्हिणसङ्घुष्टं क्रौञ्चहंसरुतायुतम् वादित्रयावसंघुष्टं कुब्जावामानिकायुतं लतागृहैश्चित्रगृहैः चम्पकाशोकशोभितैः दान्तराजातसौवर्णां वेदिकाभिः समायुतं नित्यपुष्पाफलैर्वृक्षैः वापीभिश्चोपशोभितं दान्तराजास्तसौवर्णैः संवृतं परमासनैः विविधैरन्नपानैश्च भक्ष्यैश्च विविधैरपि उपपन्नं महार्हैश्च भूषणैस्त्रिदिवोपमं तत्प्रविश्य महाराजः स्वमन्तःपुरमुद्धितं न ददर्शां प्रियं भार्यां कैकेयीं शयनोत्तमे सकामबलसंयुक्तो रत्यर्थं मनुजाधिपः अपश्यन् दयितां भार्यां पप्रच्चाविशसाद च न हि तस्या पुरा देवी तां वेलामत्यवर्तत न च राजा गृहं शून्यं प्रविवेशा कदाचन ततो गृहगतो राजा कैकेयीं पर्यपृच्छत यथा पुरमविज्ञाया स्वार्थलिप्सुमपण्डितम् प्रतिहारी तथोवाचा सन्त्रस्ता सुकृताञ्जलिः देवी देवी भृशं क्रोधागारामभिद्रुता प्रतिहार्यावचः श्रुत्वा राजा परमदुर्मनाः विशसादा पुनर्भूयो लुलितव्याकुलेन्द्रियः तत्र तां पतितां भूमौ शयानाम तथोचितां प्रतप्ता इव दुःखेन सोपश्यज्जगतीपतिः सवृद्धास्तरुणीं भार्यां प्राणेभ्योऽपि गरीयसीम् अपापः पापसङ्कल्पां ददर्शाधरणीतले लतामिव विनिष्कृतां पतितां देवतामिव किन्नरीमिव निर्धूतां त्यजुतामप्सरसां यथा मालामिव परिभ्रष्टां हरिणीमिव संयुतां करेणुमिव विदिग्धेनाविद्धां मृगयुनावने महागज इवारण्ये स्नेहात् परममर्षताम् परिमृश्य च पाणिभ्यामभिसन्त्रस्तचेतनः कामी कमलपत्राक्षीमुवाचा वनितामिदं न तेहामभिजानामि क्रोधमात्मानि संश्रितं देवी केनाभियुक्तासि केन वासि विमानिता यदिदं मम दुःखाय शेषे कल्याणि पांसुषु भूमौ शेषे किमर्थं त्वं मयि कल्याणि जीवति भूतोपहत चित्ते वा मम चित्तप्रमाथिनी सन्ति मे कुशला वैद्यास्त्वभितुष्टाश्च सर्वशः सुखितां त्वां करिष्यन्ति
व्याधिमा चक्ष्वभामिनि कस्य वा ते प्रियं कार्यं केन वा विप्रियं कृतम् कः प्रियं लभतामद्या को वा सुमहदप्रियं मारोदीर्मा च काशीस्त्वं देवी सम्परिशोषणम् अवध्यो वध्यतां को वा वध्यः को वा विमुच्यतां दरिद्रः को वा भवत्वाद्योढो द्रव्यवान् वाप्यकिञ्चनः अहं चैवामुदीयाश्च सर्वे तव वशानुगाः न ते किञ्चिदभिप्रायं व्याहन्तो महमुत्सहे आत्मनो जीवितेनापि ब्रूहि यन्मनसेच्छसि बलमात्मानि जानन्तीं न मां शङ्कितुमर्हसि करिष्यामि तव प्रीतिं सुकृतेनापि ते शपे यावदावर्तते चक्रं तावतीमेव सुन्धरा प्राचीनाः सिन्धुसौवीराः सौराष्ट्रा दक्षिणापथाः वङ्गाङ्गामगधावत्साः समृद्धा काशिकोसलाः तत्र जातं बहुद्रव्यं धनधान्यमजाविकं ततो वृणीष्ट कैकेयी यद्यत्तं मनसेच्छसि किमायासेन ते भीरो उत्तिष्ठोत्तिष्ठ शोभने तत्त्वं मे ब्रूहि कैकेयी यतस्ते भयमागतं तत्ते व्यसनविष्यामि निहारामिव रश्मिवान् तथोक्ता सा समाश्वस्ता वक्तुकामा तदप्रियं परपीडयितुं भूयो भर्तारामुपचक्रमे तत्सदिति श्रीमद्रामायणे वाल्मीकि आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायाम् अयोध्याकाण्डे कैकेय्यानुनयो नाम दशमः सर्गः अत एकादशः सर्गः वरद्वयनिर्बन्धः तं मन्मथा शरैर्विद्धं कामवेगावशानुगम् वाचा पृथिवीपालं कैकेयी दारुणं वचः नास्मि विप्रकृता देवा केचिन्नावामानिता अभिप्रायस्तु मे कश्चित्तमिच्छामि त्वया कृतं प्रतिज्ञां प्रतिजानीष्व यदि त्वं कर्तुमिच्छति अथ तद्व्याहरिष्यामि यदभिप्रार्थितं मया तामुवाचा महाराजः कैकेयीमिषतादुत्थितः कामी हस्तेन सङ्गृह्य मूर्धजेषु शुचिस्मिताम् अवलिप्तेन जानासि त्वत्तः प्रियतरो मम मनुजव्याघ्राद्रामाद्रन्यो न विद्यते तेनाजय्येन मुख्येन राघवेण महात्मना शपेते जीवनार्हेण ब्रूहि यन्मनसेच्छसि यं मुहूर्तामपश्यंस्तु न जीवेयमहं ध्रुवं तेन रामेण कैकेयी शपेते वचनक्रियम् आत्मनावात्मजैश्चान्यैः वृणेयं मनुजर्षभं तेन रामेण कैकेयी शपेते वचनक्रिया भद्रे हृदयमप्येतदनुमृत्योद्धरस्व मे एतत् सामीक्ष कैकेयी ब्रूहि यत्साधु मन्यसे बलमात्मनि पश्यन्ति न मां शङ्कितुमर्हसि करिष्यामि तव प्रीतिं सुकृतेनापि ते शपे सा तदर्थमना देवी तमभिप्रायमागतं निर्माध्यस्तस्यात् प्रहर्षाश्च बभाषे दुर्वचं वचः तेन वाक्येन संहृष्टा तमभिप्रायमात्मनः याजहारामः घोरामभ्यागतमिवान्तकम् यथा क्रमेण शपसि वरं मम ददासि च तच्छृण्वन्तो त्रयस्त्रिंशद्देवाः साग्निपुरोगमाः चन्द्रादित्यो नभश्चैवाग्रहा रात्र्याः नीदिशः जगच्छा पृथिवी चेयं सगन्धर्वासराक्षसाः निशाचराणि भूतानि गृहेषु गृहदेवताः यानि चान्यानि भूतानि जानीयुर्भाषितं तव सत्यसन्धो महातेजा धर्मज्ञः सुसमाहितः वरं मम ददात्येषा तन्मे शृण्वन्तु देवताः इति देवी महेश्वासं परिगृह्याभिषस्य च ततः परमुवाचेदं वरदं काममोहितं स्मर राजन् पुरावृत्तं तस्मिन् दैवासुरे रणे
तत्र तच्छाव यच्छत्रुस्तव जीवितमन्तर तत्र चापि मया देवाय त्वं समभिरक्षितः जाग्रत्यायतमानायास्ततो मे प्रादुदापरवरौ तौ तु दत्तौ वरौ देवा निक्षेपौ मृगयाम्यहं तवैव पृथिवीपाला सकाशे सत्यसङ्गर तत्प्रतिश्रुत्य धर्मेण न चेद्दास्यसि मे वरम् अद्यैव हि प्रहास्यामि जीवितं तद्विमानिता वाग्मात्रेण तदा राजा कैकेय्या स्ववशे कृतः प्रचस्कन्दाविनाशाय पाशं मृग इवात्मनः ततः परमवाचेदं वरदं काममोहितं वरौ यौ मे त्वया देवा तदा दत्तौ महीपते तौ तावदहमद्यैवा वक्ष्यामि शृणु मे वचः योऽभिषेकसमारम्भो राघवस्योपकल्पितः अनेनैवाभिषेकेण भरतो मेऽभिषिच्यतां यो द्वितीयो वरो देवा दत्तः प्रीतेन मे त्वया तदा दैवासुरे युद्धे तस्य कालोऽयमागतः नवपञ्च वर्षाणि दण्डकारण्यमाश्रितः चिराजिनजटाधारी रामो भवतु तापसः भरतो भजतामद्या यौवराज्यमकण्टकम् एष मे परमः कामो दत्तमेवावरं वृणे अद्य चैवाहि पश्येयं प्रयान्तं राघवं वनं स राजराजो भव सत्यसङ्गरः कुलं च शीलं च हि रक्षजन्म च परत्रवासे हि वन्दत्यनुत्तमं तपोधनः सत्यवचो हितं नृणम् स राजराजो भव सत्यसङ्गरः कुलं च शीलं च हि रक्षजन्म च परत्रवासे हि वदन्त्यनुत्तमं तपोधनाः सत्यवचो हितं नृणाम् तत्सदिति श्रीमद् रामायणे वाल्मीकि आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायाम् अयोध्याकाण्ड वरद्वय निर्बन्धो नाम एकादशः सर्गः।